हरिः ओम्। श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sriman Narayaniyam Dashakam 37 Shloka 8. गृह्णानः गृह्णानः चिकुरेषु तां खलमतिः खलमतिः शौरेः चिरं सान्त्वनैः शौरेः चिरं सान्त्वनैः शौरेश्चिरं सान्त्वनैः शौरेश्चिरं सान्त्वनैः गृह्णानश्चिकुरेषु तां खलमतिः शौरेश्चिरं सान्त्वनैः गृह्णानश्चिकुरेषु तां खलमतिः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनः आत्मज अर्पण गिरा आत्मज अर्पण गिरा नो मुञ्चन् पुनरात्मजार्पण गिरा नो मुञ्चन् पुनरात्मजार्पण गिरा प्रीतः अथ यातः गृहान् प्रीतः अथ यातः गृहान् प्रीतोऽथ यातो गृहान् प्रीतोऽथ यातो गृहान् नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथ यातो गृहान् नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथ यातो गृहान् गृह्णानश्चिकुरेषु तां खलमतिः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथ यातो गृहान् गृह्णानश्चिकुरेषु तां खलमतिः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथ यातो गृहान्। आद्यम् आद्यं त्वत्सहजं त्वत्सहजं तथा अर्पितम् अपि तथा अर्पितम् अपि आद्यं त्वत्सहजं तथार्पितमपि आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन स्नेहेन न अहन् असौ न अहन् असौ नाहन्नसौ नाहन्नसौ स्नेहेन नाहन्नसौ स्नेहेन नाहन्नसौ आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि दुष्टानामपि देवपुष्टकरुणा देवपुष्टकरुणा दृष्टा हि धीः एकदा दृष्टा हि धीः एकदा दृष्टा हि धीरेकदा दृष्टा हि धीरेकदा दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरेकदा दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरेकदा आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरेकदा आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरेकदा गृह्णानश्चिकुरेषु तां खलमतिः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथ यातो गृहान् आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरेकदा गृह्णानश्चिकुरेषु तां खलमतिः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथ यातो गृहान्। आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरे कदा। गृह्णानश्चिकुरेषु तां खलमतिः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथ यातो गृहान्। आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणां दृष्टा हि धीरे कदा। गृह्णानश्चिकुरेषु तां खलमतिः शौरेश्चिरं सान्त्वनैः नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीतोऽथ यातो गृहान्। आद्यं त्वत्सहजं तथार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामपि देवपुष्टकरुणा दृष्टा हि धीरे कदा।